ॐ नमो भगवते वासुदेवाय। अतः सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यदर्शिदितलोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीम् अनन्तः अन्तर्महार्णवमुपागतम् आदिदैत्यं तं दंष्ट्रयाद्रिम् इव वज्रधरो दधार। जातो रुचेरजनयत् सुयमान् सुयज्ञ आकूदिसूनुरमरानत दक्षिणायां लोकत्रयस्य महतीम् अहरद् यथार्तिं स्वायम्भुवेन मनुना हरिरित्यनोक्तः। जज्ञे च कर्धमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे ययात्मशमलं गुणसङ्गपङ्गम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रेरपत्यमभिकाङ्क्षद आहतुष्टो दग्धो मयाहमिति यद् भगवान् स दत्तः। यत्पादपङ्कजपरागपवित्रदेहा योगर्धिम् आपुरुभयीं यदुहैहयाध्याः तप्तं तपो विविधलोकसिसृक्षया मे आदौ सनात् स्वतपसत्सच्चतुस्सनोऽभूत् प्राकल्पसम्प्लव विनष्टम् इहात्मतत्त्वं सम्यक् जघाद मुनयो यद् अचक्षतात्मन् धर्मस्य दक्ष दुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वत्तपप्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्तु अनङ्गपृतना घटितुं न शेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुदते न दहन्त्यसह्यं सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनश्रयेत् विद्धः सपत्नि उदितः पत्रिभिरन्तिराज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मादध्रुवगतिं गृणते प्रसन्नो दिव्यास्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पतगतं द्विजवाक्यवज्रविप्लुष्टपौरुषभगं निरये पतन्तं त्रात्वार्तितो जगदि पुत्रपदं च लेवे दुग्धा वसूनि वसुधा सकलानि येन नावेरसौ वृषभ आससुधेवि सूनुर्यो वै चचार समदृग्जडयोगचर्यां यत्पारमहंस्यं ऋषयः पदमामनन्ति स्वस्थप्रशान्तकरणपरिमुक्तसङ्गः सत्रे ममास भगवान् हयशीरशातो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मगमयो अखिलदेवतात्मा वाचो बभूवुरुषति स्वसथोऽस्य नस्तः मत्स्यो युगान्धसमये मनुनोपलब्धः शोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आधाय तत्र विजहार स वेदमार्गान् क्षीरोदधौ अमरदानवयूतपानाम् उन्मग्नताम् अमृतलब्धय आदिदेवः पृष्ठेन कच्चभवपुर्विदधार गोत्रं निद्राक्षणो अद्रिपरिवर्तकशाणकण्डूः त्रैविष्टपोरुभयहास नृसिंहरूपं कृत्वा भ्रमद्भृगुडिधंशकराळवक्त्रं दैत्येन्द्रम् आसुगतया विपतन्तमाराद् ऊरौ निपात्य विदधार नखैः स्फुरन्तम् अन्धः सरस्युरुबलेन पदे गृहीतो ग्राहेण योतपदिम् अम्बुजहस्त आर्तः आहेदम् आदिपुरुष अखिललोकनाथ तीर्थश्रवश्रवण मङ्गलनामधेय श्रुत्वा हरिस्तमरणार्दिनम् अप्रमेयः चक्रायुधः पदगराज भुजादिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्मात् हस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यदिते सुतानां लोकान् विचक्रमयिमान् यदधादि यज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्चलेन याज्ञामृते पतिचरन् प्रभुभिर्न चाल्यः नार्तो बलेरयमुरुक्रमपादशौचम् आपश्यिका धृतवतो विबुधाधिपत्यं यो वै प्रतिश्रुतमृते न चिकीर्षधन्यत् आत्मानम् अङ्गशिरसा हरयेऽभिमेने
तुभ्यं च नारदभृशं भगवान् विवृद्धभावेन साधु परितुष्ट उवाच योगम् ज्ञानं च भागवतम् आत्मसतत्त्वदीपं यद्वासुदेव शरणा विदुरञ्जसैव चक्रं च दिक्षु अविहितं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसु दमं व्यदधात् स्वकीर्तिं सत्ये त्रिपृष्ठ उषधीं प्रथयन् चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुरुरुजां रुज आसु हन्ति यज्ञे च भागम् अमृतायुरवावरुन्ध आयुश्च वेदम् अनुशास्ति अवतीर्य लोके क्षत्रं शयाय विधिनो भवृतं महात्मा ब्रह्मदृग् उज्जितपदं नरकार्तिलिप्सो उद्दन्त्यसौ अवनिकण्टकमुग्रवीर्यः त्रिशब्दकृत्व उरुधार परस्वदेन अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्चत् यस्मादाद् उदधिरूढभयाङ्गवेपो मार्गं सपत्यरिपुरं हरवद्दिदक्षो दूरे सुहृन्मदितरोष सुशोनदृष्ट्या तादप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्नमहेन्द्रवाह दन्दैर्विडम्बितकगुब्जुष ऊढहासं सद्योऽसुभिः सह विनेष्यदि धारहर्तुर्विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमे सुरेतरवरूथ विमर्दितायाः क्लेशव्ययाय कलया सितकृष्णकेशः जातः करिष्यति जनान् उपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलूकिकायाः त्रैमासिकस्य च पदा शकटोपवृद्धः यत्रिङ्गथान्धरगतेन दिवि स्पृशोर्वा उन्मूलनं द्वितरथार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतोऽयपीतान् पालान् तु अजीवयत् अनुग्रहदृष्टिवृष्ट्या तच्छुद्धये अतिविषवीर्यविलोलजिह्वम् उच्चाडयिष्यदुरघं विहरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निशिनिश्शयानं दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यदि व्रजमतो अवसितान्तकालं नेत्रे पिधाय सबलो अनधिगम्य वीर्यः गृह्णीत यद्यदुपबन्धममुष्य माता सुलभं सुतस्य न तु तत्तत् अमुष्यमाते यज्जृम्भधोऽस्य वथने भुवनानि गोपी संवीक्ष्य शङ्कितमना प्रतिबोधितासीत् नन्दं च मोक्ष्यदि भयात् वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अह्न्यापृतं निशिशयानम् अतिश्रमेण लोकं विकुण्डम् उपनेष्यदि गोकुलं स्म गोपैर्मगे प्रतिहते व्रज विप्लवाय देवे विवर्षदि पशून् कृपयारिरक्षुः दर्तोच्चिलिन्द्रमिव 7 दिनानि 7 वर्षो महीद्रम् अनकैककरे सलीलं क्रीडन् वने निशिनिशाकररश्मिगौर्यां रासोन्मुखः कलपधायधमूर्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यदि शिरो दनधानुघस्य ये चे प्रलम्बकरधर्धुरकेश्यरिष्ट मल्लेबकंस यवनाकुच पौण्ड्रघात्याः अन्ये च शाल्बकविभल्भलधन्दवक्त्र सप्तोक्षसम्भरविधूरत रुक्मिमुख्याः ये वा मृदे समितिशालिन आतचापाः काम्बोजमत्स्य कुरु कैकयसृञ्जयाद्याः यास्यन्ति अदर्शनमलं बलपार्थभीम व्याजाह्वयेन हरिणा निलयं तदीयम् कालेन मीलितधियाम् अवमृश्य नॄणां
स्तोगायुषां स्वनिगमो बदधूरपारः आविर्हितस्तु अनुयुगं स हि सत्यवत्यां वेदद्रुमं विटपशो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां भूर्भिर्मयेन विहिताभिरदृश्यतोर्भिः लोकान्नताम् अधिविमोहम् अतिप्रलोभं वेषं विधाय बहुभाष्यद औपधर्म्यम् यर्ह्यालयेषु अपि सधां न हरे कथा स्यो पागण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वदा वषड् इति स्म गिरो न यत्र शास्ता भविष्यदि कलेर्भगवान् युगान्ते सर्गे तपोहं ऋषयो नवये प्रजेशा स्थाने च धर्ममगमनु अमरावनीशाः अन्ते त्वधर्महरमन्युवशासुराद्या माया विबोधय इमा पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनां कदमोर्हदीह यः पार्थिवान्यविकविर्विममे रजांसि चस्कम्बयस्वरं हसास्कलता त्रिपृष्टं यस्मात्रिसाम्य सदधानुरुकम्पयानम् नान्तं विदाम्यहं ममी मुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतो परेये गायन् गुणान् दशशतानत आदिदेवः योषोऽधुनाभिसमवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मना आश्रितपदो यदि निर्व्यलीकं ते दुस्तराम् अतितरन्ति च देवमायां नैषां ममाहम् इति स्वशृगालभक्ष्ये हि योगमायां यूयं भवश्च भगवान् अथ दैत्यवर्यः पत्नी मनो स च मनुश्च तदात्मजाश्च प्राचीन बर्हिरुपुरङ्ग उदध्रुवश्च ईश्वागुरैलमुचुकुन्द विदेहगादिः रघु अम्बरीश सखरा गयनाशु शाद्याः मान्दार्त्रलर्ग सतधनु अनुरन्दिदेवा देवव्रतो बलिरमूर्तरयो दिलीपः शौभयुधङ्ग शिबि देवलपिप्पलाद सारस्वतोद्धव पराशर भूरिसेनाः येन्ये विभीषण हनूमद् उपेन्द्रदत्त पार्ताष्टिशेन विदुरश्रुतदेववर्याः ते वै विदन्ति अतितरन्ति च देवमायां स्त्रीशूद्रहूनशभरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षास्तिर्यग्जना अपि किमु श्रुतधारणाये सश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसद परमात्मतत्त्वं शब्दो न यत्र पुरुषारगवान् क्रियातो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेदि यद्विदुरजस्रसुखं विशोकं सत्र्यं नियम्य यतयो यमकर्तहेतिं जह्युस्वराडिव निपानगनित्रमिन्द्रः स श्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमे अनुविशीर्यमाने व्योमेव तत्र पुरुषो न विशीर्यतेजः सोऽयं ते अभिहितस्तात भगवान् विश्वभावनः समासेन हरेर्नान्यत् अन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं सङ्ग्रहोऽयं विभूतीनां त्वमेतद् विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मनि अखिलाधारे इति सङ्कल्प्य वर्णय मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानं मुह्यति श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।